సునాసం మందస్మితం మకరకుండలచారుగండం బింబాదరం ఓం శ్రీ జాతశ్రీ ఆనిర్యాయ శ్రియం వయోజనితృభ్యో దధాతే శ్రియం వసానామృతత్వమాయన్ భవంతి సత్యా సమిధామి తద్రో శ్రీమావాహయామి ధృవీమావాహయామి పవిత్రీమావాహయామి ప్రమోదాయినీమావాహయామి శ్రీయే నమః ఇదమాసనం పరికల్పయామి జాతవేదసే సునవామ సోమమరాతే యతో నితః వివేదః సనః పర్షదతి దుర్గాని విశ్వానావేవ సింధుం దురితాత్యగ్నిః कात्यायनीमावाहयामि गौरीमावाहयामि महाकालीमावाहयामि महासरस्वतीमावाहयामि एते अवायुदेवताभ्यो नमः ईदमासनं परिकल्पयामि ओम पुष्पेनासनं परिकल्पयामि ओम पादयोपाच्यं समर्पयामि आमावाद्यसेति अर्घ्यं समर्पयामि सन्ना देवीत्यागमनं समर्पयामि यान्नाध्यायिति दन्तधावनं समर्पयामि तेन मे तव तेन मे ज्वलयति दन्तधावनं समर्पयामि जुह्वा शोधनं समर्पयामि यन्मे गर्भे मुलप्रक्षालनं समर्पयामि आपो इष्टेति मुलापकर्षणस्थानो ओम आपो इष्टामयोपवास्थानभूज्ये तदातन महेरणाय चक्षुषे यो वश्यपतमोरसस्तस्य वाजेतेनः तुषतीरिवमातरः तस्मातरङ्गमापगो यस्य क्षयाय जन्मद आपो जनयदाचनः मलापकर्षणस्थानं समर्पयामि श्री महालक्ष्मी देवताभ्यो नमः श्रीचक्राधिष्ठान देवताभ्यो नमः पंचामृत सपनाख्यं च कर्मणे अनुमतिं दत्त्वा ओम तत्सं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगातु भेषजो सन्नो अस्त्वद्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वम् अत्यतिष्ठद्दशाङ्गुलम् पुरुष ये वेदगुं सर्वम् यद्भूतं यच्च भव्यम् उतां दुरत्वस्येषानः यदन्नेनातिरोहते एतावानस्य महिमा अतोऽध्यायागस्य पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वोधयेत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं विक्रामतो शासनानसने अभि तस्मात् विराट जायत विराजो अभिपुरुषः स जातो अप्यरिष्यत तस्यात् भूमिमथो पुरः यत्पुरुषेण हविषः देवा यज्ञवतन्वत वसन्तो अस्यासीनाद्यो ग्रीष्म इद्मशरद्दविः सप्तास्यासन् परिदयः त्रिसप्तसमितः कृताः देवाय यज्ञं तन्वानः अबध्नं पुरुषं पशु तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयस्य ये तस्मात् यज्ञाः सर्वहुतः रुजः सामानि जज्ञरे चन्द्रागुंसि जज्ञरे तस्मात् यजस्तस्मादजायतः तस्मादस्मा अजायन्तः ये केचोपयादतः गावोह जज्ञरे तस्मात् तस्मात् ज्ञाता अजावयः यत्पुरुषं यददुरे ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः पूरो तदस्य यद्वैश्यः पद्यागुं शूद्रो अजायतः चन्द्रमा मनसो जातः
चक्षुः सूर्यो अजायतः मुखादिन्द्रस्याग्निस्य प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षो शीर्ष्णोद्योः समवर्तत पद्भ्यां भूमिर्दिशस्वोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तो आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरो नामानि कृत्वा अभिवदन्यथास्ते दाता पुरस्ताद्यमुदाजहार शक्रप्रविद्वान् प्रविशस्य तस्रः तमेवं विद्वानमृतैकभवते नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्तु देवान् तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानसजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्भूतपृथिवीरसास्य विश्वकर्मणः समवर्ततादे तस्य त्वष्टा विविधरूपमेते तत्पुरुषस्य विश्वमाजानमग्रे एताहमेतं पुरुषं महान्तो आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतैक भवते नान्यः पन्थायनाय विद्यते प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनियो मरीचीनां परमिष्यन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वयो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे प्रेष्यते लक्ष्मीस्य पत्नो अहोरात्रे पार्श्वे नक्षत्राणि रूपो अश्विनौ व्यात्तो इष्टं मनीषाणाम् अमं मनीषाणां सर्वं मनीषाणाम् ॐ तत्सं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजो सन्नो अस्तु द्विपदे सं चतुष्पदे ॐ शान्ति शान्ति शान्तिः हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजा चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामवह जातवेदो लक्ष्मीर्मनपगामिनी यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषाणः अश्वपूर्वां व्रतमध्यम् हस्तिनारप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवीञ्जुषताम् तां सोऽस्मितां हिरण्यप्राकारमार्द्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां त्वामिहोपक्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे
आदित्यवर्णे तपसोऽधिजातो वनस्पति स्तववृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायास्य बाह्य अलक्ष्मीः उपैतु मां देवसखः कीर्तिस्य मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्तिपाशमलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अपोतिमसवृद्धिं च सर्वां निर्मुद मे गृहात् गन्धद्वारान्धरादर्श नित्यपुष्टाङ्गरीषिणीम् ईश्वरीगुं सर्वभूतानां त्वामिहोपक्वये श्रियम् मनसः काममागोदिं वाचः सत्यमसीमहे पशूनां रूपमन्नस्य मयश्रे श्रियताम्यसः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यत्करणीं यस्मिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषानः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्ममयसन्निधस्स श्रिये जातश्रियानिर्याय श्रियं वयोदरद्रव्यो ददाति श्रियं वसानां मृतत्वमायन् भवन्ति सत्य समिधानि तत्रो नो लक्ष्मी प्रचोदयातु ओमिर्भोम्नाभ्योर्वरिणान्तरिक्षं महित्वा उपस्थे देव्येति मन्नादमन्नाद्यायादते आयङ्गो पृश्नि प्राणादपानत्यन्तस्य रतिरोचन यज्ञन्महिषः सुवः यद्वा क्रुद्धः परोपमान्युना यदवद्य सुकल्पमग्ने तप्तव पुनस्तोद्दीपयामसि यत्ते मन्योक्तपृथवे मनुदत्वसे आदित्यान् विश्वे तत्ते वसवस्य समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां स्तोत्रं चक्षर्मणः देवी हिरण्यगर्भिणी देवी प्रसूदरी रसने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्यङ्गी महोदरणी महोद्यतिस्थ शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरसजैः आयुपरे जलशयने स्वयं धाराज सत्यन्धोपरिमेधिनी सोपरिधत्तङ्गाय विष्णुभक्तिं महीं देवीं नमाम्यच्युतवल्लभाम् अनुद्धरायै विद्महे सर्वसिद्ध्यै च धीमहि
तन्नो धरा प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् ॐ ज्ञातवेदसे सुनवामसो ममराति यतो निदहति वेदः स नः परुषदति दुर्गाणि विश्वा नावेव सिन्धुं दुरिताप्यग्निः तामग्निवर्णां तपसा ज्वलन्ते स्वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा रोस्य बुद्धि बहुला नवुर्वे भवात्तोकायतनयाय संयो विश्वानिनो दुर्गा जातवेदः सिन्धुं ननावदुरिपादिवर्षे अग्ने अत्रिमन्मनसा गृणानो अस्माकं बोध्यतु ततनूना ऋतनादितगुं सहमानमग्रिमुग्रगुं भुवे भो परमाददस्ताभो स नः परुषदति दुर्गानि विश्वा क्षामद्देवो अपि प्रत्नोषिकमेभ्यो अध्वरेषु सनास्य होत नव्यस्य सस्ये स्वाञ्चाग्ने तनुपं विप्रयस्वा स्वभ्यञ्जसौ भगमायजस्व गोभिर्जष्टो मयजो निषेक्तं तवेन्द्र विष्णुमनुसञ्चरेम नाकस्य पृष्ठेमभिसंवसानो वैष्णवे लोकह्यमादयन्त आध्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् आध्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ मतो देव अवन्तो नायतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि धरे पदो समोढमस्य भागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपाधाभ्यः ततो धर्माणि धारयन् विष्णुः कर्माणि पश्यत यथा व्रतानि पस्पसे इन्द्रस्य युज्यस्सखा तद्विष्णो परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततो तद्विप्रासो विपन्यवो जागृवां सस्समिन्धते विष्णोर्यत्परमं पदो ॐ अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बिकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ महा तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ॐ तत्संयो रावृणीमहे तातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगातु भेषजो शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः शन्नो मित्रस्यं वरुणः शन्नो भवत्पर्यमा नमो ब्रह्मणे नमस्ते वायो
त्वामेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मावतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहना भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै सेन्नो मित्रस्यं वरुणः सेन्नो भवत्पर्यमा नमो ब्रह्मणे नमस्ते अस्त्वग्नये ओम शांति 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 वाच्यम स्वामी Namaste.